शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं चतुर्थाध्यायं पठामः गीतायाः। चतुर्थाध्याये सप्तदश श्लोकः अस्माभिः पूर्वस्यां कक्षायां पठितः। कर्मणो ह्यपि बोद्धव्यं बोद्धव्यञ्च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः इति। अत्र कर्म विकर्म अकर्म इति शब्दत्रयं तत्र उपयुक्तमस्ति। कर्म विकर्म अकर्म इति। विकर्म विषये बहु ज्ञातव्यं नास्ति। विकर्म इत्युक्ते निषिद्धकर्म। निषिद्धकर्मविषये वयं सर्वे अपि जानीमः। निषिद्धं कर्म त्यक्तव्यं, पूर्णरूपेण त्यक्तव्यम् इति। इदानीम् अस्माभिः किं ज्ञातव्यमस्ति? कर्म किम्, अकर्म किम् इति ज्ञातव्यमस्ति। अस्मिन् विषये एव अनेके अपि मोहिताः, मोहङ्गताः इति श्रीकृष्णः उक्तवान्। किं कर्म किमकर्वेति कवयोऽप्यत्र मोहिताः इति उक्तवान्। कवयः इत्युक्ते विद्वांसः, मेधाविनः अपि तस्मिन् विषये मोहिताः, मोहङ्गताः, सम्यक् द्रष्टुं न शक्नुवन्ति इति उक्तवान्। अतः अष्टादशश्लोके वदति, ज्ञानी कथं पश्यति, अज्ञानी कथं पश्यति इति। इतः प्रागपि अस्माभिः चिन्तितमस्ति, अज्ञानी विषये किं भवति? अज्ञानिविषये यद्यत् कर्म सः करोति, सः अहं कर्ता इति कर्तृत्वभावना तस्य मनसि वर्तते। तस्य अभिमानः इति वदामः, अभिमानः इत्युक्ते अहं करोमि इति अभिमानः वर्तते। परन्तु ज्ञानिविषये एवम् अभिमानः न भवति। ज्ञानिविषये देहेन्द्रियसङ्घात, कर्म इत्युक्ते देहेन्द्रियसङ्घातेन क्रियमाणं यत्किमपि कर्म, पश्यन्, शृण्वन्, स्पृशन्, जिघ्रन् इत्यादि अनेकानि कर्माणि भवन्ति खलु, तानि सर्वाण्यपि देहेन्द्रियसङ्घातेन एव क्रियमाणानि कर्माणि इति सः जानाति। अहम् इत्युक्ते मम स्वरूपः, अहं देहेन्द्रियसङ्घातात् भिन्नः अस्मि, देहेन्द्रियसङ्घातः सर्वमपि दृश्यमेव इति। यद्यत् दृश्यते तत् सर्वमपि अस्माकं स्वरूपं न भवति। उदाहरणतया मम पुरतः काचित् लेखिनी वर्तते, अहं तां पश्यामि, एतत् दृश्यम्, एषा दृश्यम् अस्ति, अहं तु दृक्। एवमेव अन्ये अनेके पदार्थास्सन्ति, अनेकानि पदार्थानि सन्ति, अनेके विषयास्सन्ति, अनेके जनास्सन्ति, तान् सर्वानपि अहं ते सर्वे अपि दृश्याः भवन्ति मम पुरतः, अहं दृक् इति। सो दृक् इत्युक्ते न तु मनः, न तु बुद्धिः। बुद्धिः इति केवलं किम् उपाधि अथवा मीडियम् इति वदामः। उपाधौ अन्तःकरणे चैतन्यप्रतिबिम्बकारणेन एव बुद्धिः एवं ग्रहीतुं शक्नोति। अतः चैतन्यस्य प्रतिफलनं न आसीत् चेत् द्रष्टुं न शक्नोति। एवं द्रष्टा इत्युक्ते शुद्धचैतन्यमेव द्रष्टा इति। अहं चैतन्यस्वरूपः इति ज्ञानी जानाति। अतः यद्यपि सः कर्माणि करोति तत् बन्धकं न भवति। कर्म बन्धकं न भवति। बन्धकमित्युक्ते पुण्यं वा पापं वा इति कर्मफलं न ददाति। तदेव स्पष्टरूपेण, स्पष्टतया अग्रिमश्लोके श्रीकृष्णः वक्ष्यति। अग्रिमश्लोके इत्युक्ते अष्टादशश्लोके श्रीकृष्णः वदति। अत्र भाष्यम् अतीव विस्तरेण वर्तते, व्याख्याः अपि विस्तरेण सन्ति, परन्तु तत्र सम्पूर्णरूपेण वयं तत्र न गच्छामः। किञ्चिदिव सूक्ष्मरूपेण इत्युक्ते संक्षिप्तरूपेण एव वयं पश्यामः तत्र श्लोकस्य व्याख्यानं कथं कृतम् इति। श्रीनिवास कृपया श्लोकं पठतु। तथैव आचार्य, कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः, स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्। उत्तमम्। अत्र पदविभागं पश्यामः। कर्मणि अकर्म यः पश्येत्, कर्मणि अकर्म यः पश्येत्, अकर्मणि च कर्म यः पश्येत्। पश्येत् इति अत्रापि अनुगतो भवति।
కర్మణి చ కర్మ యః పశ్యేత్ సహ బుద్ధిమాన్ మనుష్యేషు సహ బుద్ధిమాన్ మనుష్యేషు సహ యుక్త కృత్స్న కర్మకృత్ కృత్స్న కర్మకృత్ ఇది ఏకమేవ పదం. కర్మాణి అకర్మయః పశ్యేత్. సో లోకదృష్ట్యా వయం పశ్యామః కశ్చిత్ కర్మ కరోతి కశ్చిత్ కర్మ కరోతి. కర్మణి అకర్మ అత్ర ప్రథమ శ్లో ప్రథమవాక్యే జ్ఞానీకృతం కర్మ అత్ర వివక్షితం. జ్ఞానినా కృతం కర్మ అత్ర వివక్షితం. జ్ఞానీ కర్మ కరోతి. ఉదాహరణతయా శ్రీరామ కర్మాణి కరోతి, శ్రీకృష్ణ కర్మాణి కరోతి, అథవా వశిష్ట వా అన్య శుకం హర్షి వా శుకం హర్షి కిమపి కర్మ కరోతి, తత్ర అధ్యాపనం ఇత్యాదికం కరోతి. ఏవం సర్వాణి కర్మాణి కుర్వంతి ఖలు జ్ఞానినః అపి కర్మాణి కుర్వంతి ఏవ. అతః తత్ర తేషాం కర్మసు కర్మణి స్పష్ట అత్ర యద్యపి ఇది ఏతత్ జ్ఞానకర్మ జ్ఞానికర్మ ఇది న ఉక్తం తథాపి కర్మణి అకర్మ కదా భవతి ఇత్యుక్తే జ్ఞానికర్మ ఏవ అకర్మ భవతి ఇది. లౌకికాః జ్ఞాని కించిత్ కర్మ కరోతి, జనకః రాజ్యపాలనం కరోతి. జనకః రాజ్యపాలనం కరోతి చేద్ అపి తస్య కర్మ బంధకం న భవతి. కస్మాత్ కారణాత్ ఇత్యుక్తే తస్య అభిమానః న భవతి, అభిమానః నాస్తి తస్య తస్య ఇది. అతః తస్య కర్మ కర్మణి అకర్మ యః పశ్యేత్. లౌకికాః కథం పశ్యంతి, జనాః సర్వేపి కిం పశ్యంతి, ఓ జనకః మహాన్ రాజా సమ్యక్ రాజ్యపాలనం కరోతి, అనేకాని కర్మాణి కరోతి ఇది. కర్మ తత్ర ఆక్షిపంతి, కర్మ తత్ర ఎస్ కర్మ వర్తతే ఇది వదంతి. పరంతు జ్ఞానీ కథం పశ్యతి, జ్ఞానీ జ్ఞానినః దృష్ట్యా తత్ సర్వమపి అకర్మ. జనకస్య దృష్ట్యా అపి తత్సర్వమపి అకర్మ ఏవ. జనకస్య దృష్ట్యా అపి తత్సర్వమపి అహం కరోమి ఇతి సహన చింతయతి. అన్యే జ్ఞానినః అపి జానంతి తత్సర్వమపి అకర్మ ఇతి జానంతి. కర్మణి అకర్మ యః పశ్యేత్. ఏవమేవ అకర్మణి అకర్మ కశ్చిత్ తూష్ణీం తిష్టతి, కశ్చిత్ ముముక్షుః ప్రాయః ముముక్షుః వా పరప్రతారకః ఇతి న చింతయామః. పరప్రతారకః ఇత్యుక్తే అన్యాన్ ప్రతారయితుం, ప్రతారణం ఇత్యుక్తే డిసీవింగ్. ఏవం కరోతి సిన్సియర్లీ, సిన్సియర్లీ ఇత్యుక్తే శ్రద్ధయా ఏవ ముముక్షుః భూత్వా యః కశ్చిత్ తత్ర ఉపవిశతి. పరంతు సంపూర్ణతయా శాస్త్రజ్ఞానం నాస్తి, అతః కించిత్ తూష్ణీం తిష్టతి, అహం కిమపి న కరోమి ఇతి చింతయతి. కిమపి న కరోమి, అహం ఇదానీం కిమపి న కరోమి ఇతి చింతయతి. పరంతు తస్య కర్తృత్వ భావన వర్తతే. దేహేంద్రియాదిషు అహం అహమితి ప్రత్యయ వర్తతే. అహం ప్రత్యయ యావత్ పర్యంతం వర్తతే తావత్ పర్యంతం కిం భవతి, తావత్ పర్యంతం కర్మ బంధకమేవ భవతి. యద్యపి సః తూష్ణీం తిష్టతి తదపి కర్మ ఏవ భవతి ఇతి. అకర్మణి చ కర్మ యః. జ్ఞానీ తత్ర కిం పశ్యతి, అజ్ఞాని దృష్ట్యా లౌకికదృష్ట్యా కిం చింతయంతి తే. లౌకికదృష్ట్యా యదా జనకః కార్యాణి కరోతి, లౌకికాః సర్వే చింతయంతి, జనకః అనేకాని కర్మాణి కరోతి ఇతి. అన్యః కశ్చిత్ తూష్ణీం తిష్టతి, లౌకికాః కిం చింతయంతి, లౌకికాః తం దృష్ట్వా ఓ సః కిమపి కార్యం న కరోతి, సః కిమపి తూష్ణీం తిష్టతి, సర్వదా కిం ధ్యానే నిమగ్నః వర్తతే అథవా యోగే నిమగ్నః వర్తతే ఇతి జనాః చింతయంతి. పరంతు జ్ఞానీ జానాతి సః తూష్ణీం తిష్టతి ఇతి. ఏవం అకర్మణి చ కర్మ యః. తూష్ణీం ఆసనమపి కర్మ ఏవ. తూష్ణీం స్థితిః, తూష్ణీం స్థితిః అథవా తూష్ణీం ఆసనం అపి కర్మ ఏవ. జ్ఞానీదృష్ట్యా తత్ కర్మ, పరంతు లౌకికదృష్ట్యా అకర్మ ఏవ. ఏవం యః పశ్యతి సః బుద్ధిమాన్ మనుష్యేషు, సః మనుష్యేషు బుద్ధిమాన్. సః సః యుక్తః, యుక్తః ఇత్యుక్తే సమ్యక్ జ్ఞానేన యుక్తః. యుక్తశబ్దః, యుక్తః ఇత్యుక్తే యోక్డ్ అసోషియేటెడ్ ఇది ఆంగ్లభాషాయాం వదామః ఖలు. యుక్తః ఇత్యుక్తే యోక్డ్ అర్థాత్ జ్ఞానేన యుక్తః. కేన యుక్తః? జ్ఞానేన యుక్తః. కసం కీదృశేన జ్ఞానేన ఇత్యుక్తే సమ్యక్ జ్ఞానేన యుక్తః ఇది. జ్ఞానేన యుక్తః కృత్స్న కర్మ కృత్, కృత్స్న కర్మ, కృత్స్నం కర్మ. కృత్స్నం ఇత్యుక్తే సమస్తమితి. అహం కిమపి యజ్ఞం కరోమి, యజ్ఞం కృత్వా కిమపి పుణ్యం వా కిమపి లభతి అథవా స్వర్గలోకం ప్రాప్నోమి. అహం స్వర్గలోకం ప్రాప్నోమి, స్వర్గలోక వాసః అపి తత్ర వాసస్యాపి కాలపరిమితిః వర్తతే. కాలపరిమితిః యావత్ పుణ్యం భవతి తావత్ తదనుసారేణ ఏవ తత్ర కాలపరిమాణం భవతి. కించిత్ తత్ర గణకాః భవంతి, మహాభారతాది గ్రంథేషు కథాః అపి భవంతి.
तव पुण्यं समाप्तमस्ति इदानीं त्वया गन्तव्यं महाशय इति ते मर्या ते सम्मानं कृत्वा प्रेषयन्ति पुनः एवं भवति तत्र कालपरिमितिः भवति अहम् इतोपि यज्ञानि कृत्वा अधिकानि यज्ञानि अधिकान् यज्ञान् कृत्वा अहं महान्तं महत् पुण्यम् अर्जयामि पुण्यम् अर्जयित्वा स्वर्गलोके दीर्घकालपर्यन्तं तत्र तत्र भविष्यामि अथवा स्वर्गलोकः एवमेव अन्ये लोकाः भवन्ति खलु लोकाः सर्वेपि कथासु वयं पश्यामः रामायणादिकथासु वयं पश्यामः अनेके ऋषयः तत्र अरण्यकाण्डे रामः यदा अरण्ये गच्छति तदा शरभङ्गमहर्षि शरभङ्गः सुतीक्ष्णः इत्यादि महर्षयः तत्र सन्ति खलु ते सर्वेपि वदन्ति मम तपः तपसः फलं तुभ्यं दास्यामि लोकान् सर्वान् अहं जितवान् तान् लोकान् अहं प्रदास्यामि इति वदन्ति परन्तु रामः वदति लोकाः मास्तु अहमेव साधयिष्यामि इति रामः वदति एवं लोकानां साधनम् एवं एतत् कर्म कृत्वा अहम् इमं लोकं साधितवान् सम्पादितवान् इति चिन्तयति एवं लोकेषु वासः इति लोकेषु वासः अपि सीमितः अथवा परिमितः परन्तु कृत्स्नकर्म कृत् कथं भवति अयं कृत्स्नकर्म कृत् इत्युक्ते सर्वाणि कर्माणि करोति इति अत्र अर्थः सर्वाणि कर्माणि कृतवान् एव सः कृतकृत्यः यानि यानि कर्माणि कर्तव्यानि आसन् तानि तानि सर्वाणि कृतानि एव इति परन्तु सः किमपि न कृतवान् सः तूष्णीम् आत्मविचारं कृतवान् तूष्णीम् आत्मज्ञानं प्राप्तवान् आत्मज्ञानं प्राप्य इदानीं मुक्तः सः किं तस्य स्थितिः ब्रह्मानन्दे स्थितः ब्रह्मानन्दे स्थितोऽस्ति एवं ब्रह्मानन्दे स्थितस्य पुरुषस्य लोकाः सर्वे अपि अल्पाः एव दृश्यन्ते लोकाः सर्वाः अपि लोकप्राप्तिः इत्यादिकं सर्वमपि अतीव अथवा अत्यन्तम् अल्पं दृश्यते एव स्वर्गलोकप्राप्तिः इत्युक्ते अत्यन्तम् अल्पमेव अन्यः लोकः अन्यस्य लोकस्य प्राप्तिः इत्युक्ते तदपि अल्पमेव एवम् एतानि सर्वाण्यपि अल्पानि भवन्ति एव ब्रह्मानन्दस्य लेशाः एव एते लोकाः सर्वे अपि लोकेषु यो वासः भवति लोकेषु यो यत् किं सुखं भवति तत्सर्वमपि ब्रह्मानन्दे लेशः एव भवति इति कारणेन कृत्स्नकर्म कृत्स्नम् इत्युक्ते समस्तानि कर्माणि कुर्वन्नपि यावन्तं यत् सुखं प्राप्नोति मनुष्यः तत् सुखमपि ब्रह्मानन्दे लेश एव इति अत्र वेदान्तशास्त्रस्य सिद्धान्तः ब्रह्मानन्द इत्युक्ते तस्य परिमितिः नास्ति तत्र पुनरावृत्तिः इति नास्ति एत सर्वे अन्यकर्मसु किं भवति अन्यकर्मसु कर्मफलं भवतु यदा तत्र चर्चा वर्तते कठोपनिषदि प्रारम्भे एव यमः वदति नचिकेतं प्रति अहं दीर्घमायुं दास्यामि बहुकालपर्यन्तं भवान् तत्र देवलोकेषु तिष्ठतु इत्येवं वदति खलु सः नचिकेतः अपि जानाति तस्य परिमितिः वर्तते इति एवं यद्यपि महत्पुण्यं वर्तते तत्सर्वमपि अतीव अत्यन्तं स्वल्पमेव भवति ब्रह्मानन्दस्य अपेक्षया इति तुलनया ब्रह्मानन्देन तुलनां कुर्मः चेत् ब्रह्मानन्दः इत्युक्ते तत् निरतिशयम् आनन्दं तत्र निरतिशय आनन्दः तत्र तेन तुल्यः आनन्दः न भवति इति कारणात् कृत्स्नकर्म कृत् सर्वाणि कर्माणि कृतानि तेन सर्वेषु लोकेषु कामचारो भवति इत्यपि उपनिषदः वदन्ति कामचारो भवति इत्युक्ते यदि स्वर्गलोकं द्रष्टुमिच्छति चेत् स्वर्गलोकमपि पश्यति स्वर्गलोके न तिष्ठति तूष्णीम् एवम् उक्तं सर्वलोकेषु कामचारः भवति सर्वेषु लोकेषु कामचारो भवति इत्युक्ते स्वर्गलोकं गत्वा तत्र नाट्यं दृष्ट्वा गच्छति अन्यत्र गत्वा किमपि अन्यत् दृष्ट्वा गच्छति इति न एवं न चिन्तनीयं परन्तु सर्वेषु लोकेषु यः आनन्दः वर्तते तत्सर्वमपि ब्रह्मानन्दस्य लेशः एव इति अवगन्तव्यम् अत्र वयं किं भाष्यं यदि पश्यामः चेत् शङ्कराचार्याणां भाष्ये द्वित्राणि वाक्यानि अत्र वयं पश्यामः चेत् तत्र शङ्कराचार्याः वदन्ति कर्मणि इति शब्दः वर्तते खलु कर्मणि इत्यत्र
विभक्तिः का विभक्तिः इत्युक्ते सप्तमी विभक्तिः. सप्तमी इत्युक्ते सप्तमी त्रिविधा भवति इति कथम्? अधिकरणसप्तमी इति एकं वर्तते, एका वर्तते. अधिकरणम् इत्युक्ते कुण्डे बदराणि इति कुण्डे बदराणि इति शङ्कराचार्याः वदन्ति. कुण्डे बदराणि इत्युक्ते घटे फलानि इति. बदराणि इत्युक्ते बदरीफलानि, घटे फलानि सन्ति, घटः वर्तते, घटे फलानि वर्तन्ते इतिवत् कर्मणि अकर्म इति वक्तुं शक्नुमः वा? इत्युक्ते कर्म इति भावपदार्थः, अकर्म इति अभावपदार्थः, तत्र अभावपदार्थः तत्र वर्तते इति वक्तुं न शक्नुमः. अतः अधिकरणसप्तमी न भवति. अन्यत् भवति, अन्यथा कथं? तिलेषु तैलम् इति अन्यत् उदाहरणं सप्तमी विभक्तेः. सप्तमी विभक्तौ किं? तिले तैले, तिलेषु तैलं, तिलेषु तैलं सर्वत्र व्याप्य वर्तते. एवम् अकर्म कर्मणि अकर्म इति अवगन्तुं शक्नुमः वा इति? इत्युक्ते तदपि न युज्यते. घटे फलानि इव इति अपि न द्रष्टुं शक्नुमः. एवमेव तिलेषु तैलमिव सर्वत्र सर्वत्र व्याप्तम् इत्यपि न द्रष्टुं शक्नुमः. तर्हि कथम् अवगन्तव्यम् इत्युक्ते मोक्षे इच्छा अस्ति इति अन्यः प्रयोगः. मोक्षे इच्छा अस्ति अथवा साहित्ये इच्छा अस्ति, चलनचित्रेषु इच्छा अस्ति इति अहं वदामि चेत् तत्र किं? मोक्षे इच्छा अस्ति, अत्र मोक्षविषये इच्छा अस्ति, चलनचित्रविषये इच्छा अस्ति इति तत्र विषयसप्तमी इति कदा वदन्ति. शङ्कराचार्याः कदा कदा व्याकरणविषयविशेषाण्यपि वदन्ति. कस्मात् कारणात् इत्युक्ते अर्थः कथं स्वीकर्तव्यः इति कारणेन, अर्थः तत्र कथं स्वीकर्तव्यः इति. कर्मण्यकर्म यः पश्येत् इत्युक्ते प्रश्नः भवति, एकः प्रश्नः अस्माकं मनसि भवति. किं वयं सर्वे पश्यामः खलु, वयं सर्वे पश्यामः कश्चित् मनुष्यः कर्माणि करोति, जनकः राज्यपालनं करोति, कश्चित् अन्यः तपस्वी अरण्ये तूष्णीं तिष्ठति, सः कर्माणि करोति, अयं कर्माणि न करोति, इदम् इति वयं जानीमः एव. तत्र किं कस्मात् विरुद्धं वदति श्रीकृष्णः इति प्रश्नः भवति. परन्तु श्रीकृष्णः वदति भवन्तः भवतां दृष्टिः दोषपूरितमस्ति, दोषपूरिता वर्तते, भवतां दृष्टिः समीचीना नास्ति इति श्रीकृष्णः वदति. तर्हि समीचीना दृष्टिः कथम् इति कथम् अस्माकं वयं प्रत्यक्षतया प्रत्यक्षं पश्यामः खलु, यद् भवान् वदति तत् प्रत्यक्षविरुद्धम् इति वयं चिन्तयामः. तत्र शङ्कराचार्याः उदाहरणद्वयं ददति. शङ्कराचार्याः उदाहरणद्वयं ददति. प्रथमम् उदाहरणमेवमस्ति, कश्चित् नौकायाम् उपविश्य, वयमपि कदा कदा समुद्रयानं न नदीयानं कुर्मः. नदीयानम् इत्युक्ते न केवलं नद्याः तरणं, परन्तु नदी यथा गच्छति नद्याः प्रवाहगत्या एव वयमपि गच्छामः. एकस्मात् प्रदेशात् अन्यत् प्रदेशं प्रति वयं गच्छामः. अनेकेषु प्रदेशेषु, देशे अनेकेषु प्रदेशेषु एवं वयं पश्यामः. उदाहरणतया गोदावरी वयं गच्छामः चेत् गोदावरी एकस्मिन् प्रान्ते उपविश्य राजमण्ड्रिपर्यन्तं वयं गन्तुं शक्नुमः. एवं नदी प्रवाहः यथा भवति, प्रवाहमनुसृत्य वयमपि गन्तुं शक्नुमः. यदा वयं प्रवाहमनुसृत्य गन्तुं गच्छामः, तत्रापि मोटर् बोट् इत्यादिकं भवति चेत् शीघ्रेण अपि गच्छामः. यदा वयं गच्छामः तदा किं तत्र पार्श्वस्थाः नदीकूलस्थाः वृक्षाः भवन्ति खलु, वयं तूष्णीं नदीमेव दृष्ट्वा नद्याः उपरि एव अस्माकं दृष्टिः वर्तते. पार्श्वस्थाः वृक्षाः सन्ति. अस्माकं अस्माकं मनसि कथं भावना वर्तते? वृक्षाः प्रतिकूल गत्या गच्छन्ति इति अस्माकं मनसि एवं भावना भवति, अनुभवः भवति. वयम् अग्रे गच्छामः, वृक्षाः सर्वेपि प्रतिकूलगत्या गच्छन्ति इति अस्माकं मनसि अनुभवः भवति. तत्र किं? वृक्षेषु किमपि चलनं नास्ति. यद्यपि वृक्षेषु चलनं नास्ति तथापि वयं तत्र चलनस्य अध्यासं कुर्मः. तत्र वृक्षाः चलन्ति इति अत्र चलनं तत्र आरोपितमस्ति. एवमेव
अविक्रिये आत्मनि, आत्मा इत्युक्ते आत्मा अथवा ब्रह्म इत्युक्ते निष्क्रियं निष्कलं शान्तम् अविक्रियम् इत्यादि शब्दाः सन्ति खलु, अविक्रिये ब्रह्मणि वयं किञ्चित् विकारं तत्र आरोपयामः, तत्र ओ आत्मनि कर्तृत्वम् अहं वयम् आरोपयामः इति, तत्र अकर्मणि कर्मदर्शनं तत्र भवति. कर्मणि अकर्म इत्युक्ते किम्? अत्र शङ्कराचार्याः अन्यत् उदाहरणं ददति. किम् उदाहरणतया? वयम् एकस्मिन् प्रदेशे स्थिताः, बहु दूरे कश्चित् चलन् वर्तते, सः बहु दूरे वर्तते इति कारणात् यद्यपि सः चलन् वर्तते तथापि वयं चिन्तयामः सः तूष्णीं तिष्ठति एव न चलति इत्येव चिन्तयामः. यदि किञ्चित् कालपर्यन्तं पश्यामः चेत् शनैश्शनैः तत्र किमपि अवगन्तुं शक्नुमः, परन्तु वयं तूष्णीं पश्यामः चेत् सः चलन् नास्ति, सः तत्र स्थितः अस्ति इति वयं पश्यामः. यद्यपि चलनं वर्तते तत्र वयं न पश्यामः, चलनं न पश्यामः. एवं तत्र कर्मणि अकर्म वयं पश्यामः, तदपि प्रत्यक्षम् इव भाति, परन्तु सत्यं नास्ति, परन्तु सत्यं न भवति. अतः यद्यपि प्रत्यक्ष यद्यद्वयं प्रत्यक्षरूपेण पश्यामः, प्रत्यक्षम् इव पश्यामः, तत्तत् सर्वमपि सत्यं न भवति इति ज्ञातव्यम् इति शङ्कराचार्याणाम् उद्देशः. अतः अत्र वयं यदि एतत् उदाहरणं स्वीकृत्य अत्र दार्ष्टान्तिके इत्युक्ते आत्मविषये वयं तत्र स्थापयामः, तत्र किं पश्यामः? कश्चित् आत्मज्ञानी वर्तते, आत्मज्ञानिनः अहम् इति अभिमानः न भवति, कर्तृत्वं नास्ति, लोकदृष्ट्या सः अनेकानि कर्माणि करोति, परन्तु शास्त्रदृष्ट्या अथवा परमार्थदृष्ट्या शङ्कराचार्यः परमार्थिकरूपेण तत् अकर्मैव इति वदन्ति. परमार्थिकदृष्ट्या, व्यवहारदृष्ट्या अथवा व्यवहारदृष्ट्या इत्यपि न, लौकिकदृष्ट्या, लौकिकानां दृष्ट्या सः कर्माणि करोति, परन्तु परमार्थदृष्ट्या सः कर्माणि न करोति. एवं कश्चित् अनात्मज्ञः तूष्णीं तिष्ठति, प्रायः सः साधकः वा मुमुक्षुः वा किमपि भवतु, परन्तु अनात्मज्ञः, आत्मज्ञानम् एतावत्पर्यन्तं न प्राप्तवान्, अतः सः चिन्तयति अहं तूष्णीं स्थितोऽस्मि इति चिन्तयति. लोकदृष्ट्या अन्यत्, लोकदृष्ट्या किं? सः तस्य कर्म अकर्म इति लोकदृष्टिः, परन्तु परमार्थदृष्ट्या तत् कर्म इव भवति. परमार्थदृष्ट्या कर्म कथं भवति? तस्य अहम् इति भावना वर्तते, देहेन्द्रियाणां विषये तस्य भावना वर्तते, देहेन्द्रियाणि किमपि कर्माणि न कुर्वन्ति, अहं कर्माणि न करोमि इति सः चिन्तयति. अतः यावत्पर्यन्तं देहेन्द्रियाभिमानः वर्तते तावत्पर्यन्तं यद्यपि सः तूष्णीं तिष्ठति तथापि तूष्णीम् आसनम् अपि कर्मैव भवति, परमार्थदृष्ट्या कर्मैव इति तत्र शङ्कराचार्याणां तत्र भाष्यस्य सारभूतः विषयः. तत्र अधिकरणसप्तमी न भवति इति ज्ञातव्यं. विषयसप्तमी इत्युक्ते कर्मणि अकर्मयः पश्येत्, कर्मविषये यदा कर्मणि इति शब्दः भवति, कर्मणि इति शब्दस्य अर्थः कथं स्वीकर्तव्यः? कर्मणि इस् ईक्वल् टु कर्मविषये इति. कर्मविषये अकर्म पश्यति, अकर्मविषये अकर्मणि च कर्मयः इत्यत्र अकर्मणि इत्युक्ते अकर्मणि इस् ईक्वल् टु अकर्मविषये कर्म पश्यति इति. प्रथमवाक्यं ज्ञानिकर्म अकर्म भवति. द्वितीयपादे किम् उक्तम्? अज्ञानिना कृतं कर्म. सः यद्यपि कर्माणि न करोति तथापि तस्य तत् तूष्णीम् आसनमपि कर्म इव भवति इति तत्र विषयः. इदानीम् अनन्तरश्लोकं पश्यामः. अत्र किञ्चित् अवगतमिति मन्ये. उदाहरणद्वयं ददति तूष्णीं शङ्कराचार्याणाम् उदाहरणद्वयं किमर्थं दत्तम् इत्युक्ते यद्यद्वयं प्रत्यक्षरूपेण वयं पश्यामः इति चिन्तयामः तत्रापि किं विरोधदर्शनमेव भवति. वयं सम्यक् अस्माकं सम्यक् दर्शनं नास्ति, वयं सम्यक् न पश्यामः. अत एव
ज्ञानदृष्टिः कथं भवति इति विश्लेषितुं विश्लेषयितुं शङ्कराचार्याः उदाहरणद्वयं ददति एवम् अनन्तरश्लोकं पठतु श्रीनिवास तथैव आचार्य यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः उत्तमम् अत्र अस्मिन् श्लोके अपि ज्ञानिनः कर्म कथं भवति ज्ञानिनः कर्म कथं भवति इति शङ्कराचार्यः श्रीकृष्णः विवृणोति यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः इति एकमेव पदं ज्ञानाग्निदग्धकर्माणम् इत्यपि एकमेव पदं तम् आहुः पण्डितं बुधाः अत्र वाक्यं किम् एकमेव वाक्यं यस्य मनुष्यस्य सर्वे समारम्भाः इत्युक्ते सर्वाणि कर्माणि कामसङ्कल्पवर्जिताः भवन्ति तं ज्ञानाग्निदग्धकर्माणं बुधाः पण्डितं वदन्ति पण्डितम् आहुः यस्य सर्वाणि कर्माणि अपि कामसङ्कल्पवर्जितानि भवन्ति तं ज्ञानाग्निदग्धकर्माणं बुधाः पण्डितं वदन्ति इति सम्पूर्णम् एकमेव श्लोकः एकमेव वाक्यम् अत्र इदानीं शब्दान् पश्यामः यस्य इति इत्यत्र अत्र ज्ञानिनः प्रसक्तिः खलु यस्य अत्र इदानीं प्रसक्तिः एकस्य इत्युक्ते ज्ञानिनः प्रसक्तिः यस्य ज्ञानिनः सर्वे समारम्भाः सर्वे इत्युक्ते अनेकानि कर्माणि भवन्ति वैदिकानि कर्माणि भवन्ति लौकिकानि कर्माण्यपि भवन्ति अत्र सर्वे इति शब्देन वैदिकानि कर्माणि लौकिकानि कर्माणि सर्वाण्यपि स्वीकर्तव्यानि लौकिकानि कर्माणि इत्युक्ते उदाहरणतया आल् सोशल् वर्क्स् इति आधुनिककाले वदामः खलु सोशल् वर्क्स् इत्यादिकं सर्वीस् आक्टिविटीस् इति वदामः कुत्रचित् कश्चित् जलव्यवस्थां करोति कश्चित् विद्युद्व्यवस्थां करोति कश्चित् किमपि दानं करोति एतानि कर्माणि सर्वाण्यपि लौकिककर्माणि एवं सर्वे समारम्भाः आरभ्यते इति आरम्भः सम् इति उदाहरणम् उपसर्गेण धात्वर्थो बलादन्य अन्यत्र नीयते इति श्लोकः उपसर्गः किं सम् इति उपसर्गः एव आरभ्यते इति आरम्भः समारम्भः इत्युक्ते कार्यम् अथवा समारम्भाः इत्युक्ते कार्याणि अथवा कर्माणि इति अनन्तरं कामसङ्कल्पवर्जिताः कामः इत्युक्ते वाञ्छा इच्छा फलतृष्णा इति सङ्कल्पः इति कामः प्रथमं वा सङ्कल्पः प्रथमं वा सङ्कल्पः प्रथमं कामस्य मूलं सङ्कल्पः इति वदन्ति एकः कश्चित् श्लोकः वर्तते काम जानामि ते मूलं सङ्कल्पात् किल जायसे इति कश्चित् श्लोकः वर्तते हे काम अहं तव मूलं जानामि सङ्कल्पात् किल जायसे त्वं सङ्कल्पादेव जायसे सङ्कल्पः इत्यपि पूर्वमपि अस्माभिः दृष्टः अयं शब्दः मया शोभनाध्यासः इत्यपि शब्दः उक्तः खलु मधुसूदनसरस्वतीमहाशयः स्वकीये व्याख्याने किं वदन्ति शोभनाध्यास इति वदन्ति शोभनाध्यास इत्युक्ते कस्मिंश्चित् वस्तुनि शोभनभावस्य अध्यासम् इत्युक्ते ओ इदम् अत्यन्तं समीचीनं वर्तते अत्यन्तं मनोहरं वर्तते यदि भवान् प्राप्नोति चेत् भवान् सुखी भवति सर्वदा सर्वत्र अनुदिनं वयं टी वी माध्यमेषु वयं पश्यामः एव टी वी माध्यमेषु यदा यदा टीवीम् उद्घाटयामः तदा टी वी मध्ये अड्वर्टैस्मेण्ट्स् इति भवन्ति अड्वर्टैस्मेण्ट्स् मध्ये किं भवति तत्सर्वमपि शोभनाध्यास एव शोभनाध्यास इत्युक्ते शोभनम् एतत् सर्वमपि भवते सुखं ददति एतानि सर्वाणि वस्तून्यपि भवते सुखं ददति स्वीकुर्वन्तु इति काचित् सुन्दरी तत्र आगच्छति अथवा किमपि लेपनं स्वशरीरे लेपनं करोति दर्शयति अपि कथं लेपनं करणीयम् इति दर्शयति
अथवा किमपि वस्तुं दृष्ट्वा कथम् ओ तेन तेन वस्तुना कथम् अहम् आनन्दी अथवा आनन्दिनी अस्मि इति सः सः वदति. एवं वयं तां दृष्ट्वा वयं सर्वे अपि ओ इदं प्राप्तव्यं मया अपि प्राप्तव्यम् इति वयमपि चिन्तयामः. स एव शोभनाध्यास इति. शोभनाध्यासवशादेव कामः जायते, तृष्णा जायते. अत एव कामसङ्कल्पवर्जिताः इत्युक्ते कामेण कामेण अपि वर्जिताः. यद्यपि कामेण वर्जिताः तत्रापि सङ्कल्पः भवितुमर्हति. सङ्कल्पेनापि वर्जिताः, सङ्कल्पेन कामेण वर्जिताः, सङ्कल्पेनापि वर्जिताः, सङ्कल्पः अपि मास्तु इति. सङ्कल्पस्य त्यागः करणीयः प्रथमम्. अस्माभिः किं करणीयं? यदि सङ्कल्पस्य त्यागः भवति चेत् तदा कामस्यापि त्यागः शनैश्चनैः भवति एव. कामः कदा उत्पद्यते? सङ्कल्पः भवति चेदेव, शोभनाध्यासः भवति चेदेव कामः उत्पद्यते. अथवा शोभनाध्यासमेव वयं कुठारं स्वीकृत्य छेदनं कुर्मः. कुठारम् इत्युक्ते विचारः परिशीलनम् इति कुठारः वर्तते खलु अस्माकं समीपे. विचारः सर्वस्यापि विचारः, परिशीलनं समीक्षा इति करणेन दोषविषयेषु दोषदृष्टिः इत्यपि अस्माकं समीपे कश्चित् कुठारः वर्तते. तं कुठारं स्वीकृत्य यदि परिशीलयामः तर्हि शोभनाध्यासः निर्गच्छति. यदा शोभनाध्यासः निर्गच्छति तदा कामः अपि निर्गच्छति एव. एवं ज्ञानसङ्कल्पवर्जितः समीचीनत्वबुद्धिः इति वदन्ति. सङ्कल्पशब्दस्य अर्थः समीचीनत्वबुद्धिः इति. तर्हि ज्ञानाग्निना कर्माणि दग्धानि भवन्ति. ज्ञानमेव अग्निः इति. ज्ञानम् अस्माकं वेदान्तग्रन्थेषु ज्ञानं कृपाणेन सह तस्य उपमा वर्तते. कृपाणमित्युक्ते असिः, ज्ञानासि इति. कृपाणमित्युक्ते सुवर्ण. एवमेव ज्ञानाग्नि इति वदन्ति. ज्ञानप्लवेन इति अन्यत् उपमानं वर्तते. प्लवः इत्युक्ते नौका. एवम् अनेकानि उपमानानि भवन्ति ज्ञानशब्दस्य. तत्र एकम् उपमानम् अग्निः इति. ज्ञानमेव अग्निः इति. तेन अग्निना, ज्ञानाग्निना दग्धानि कर्माणि यस्य, स ज्ञानाग्निदग्धकर्म इति एक एव शब्दः. ज्ञानाग्निना, ज्ञानमेव अग्निः, ज्ञानाग्निना सर्वाणि कर्माणि दग्धानि अपि. अर्थात् यद्यपि सः कर्माणि करोति तानि सर्वाणि कर्माण्यपि दग्धबीजानि सन्ति भवन्ति इति. कर्माणि किं कर्म यदा वयं किमपि कर्म कुर्मः तत्र किं भवति? तत्र फलबीजं वर्तते. फलस्य कर्माणि फलं ददति एव. कर्माणि सर्वाण्यपि फलं ददति एव. फलं ददति इत्युक्ते फलस्य बीजं वर्तते. बीजमपेक्षितं खलु, बीजः अपेक्षितः खलु. बीजः इदानीं दग्धः. कथं दग्धः इत्युक्ते ज्ञानाग्निना दग्धः. कर्म वर्तते परन्तु बीजं दग्धमेव, बीजः दग्ध एव. एवं ज्ञानाग्निदग्धकर्माणम् एवं भवति चेत् बीजः दग्धः इति कारणात् बीजः पुनः न प्रोरोहते. यदि दग्धबीजास्सन्ति, दग्धबीजन्यायः इति वेदान्तशास्त्रे वर्तते. पतञ्जलियोगसूत्रेषु अपि वर्तते दग्धबीजन्यायः इति. निर्बीजसमाधिः इत्यपि वदन्ति. दग्धबीजन्यायः इत्यपि वर्तते वेदान्तशास्त्रे वर्तते. पतञ्जलियोगसूत्रेषु अपि वर्तते. एवं यदा बीजः दग्धः भवति तदा न प्ररोहति खलु. प्ररोहणम् इत्युक्ते स्प्रौटिङ्ग् न भवति. अतः वृक्षः वर्धते, फलं ददाति इति किमपि न भवति. एवं ज्ञानी दग्धकर्मा भवति. ज्ञानाग्निना दग्धकर्मा भवति. ज्ञानाग्निदग्धकर्माणम् इति द्वितीया विभक्ति. तं बुधाः पण्डिताः आत्मज्ञाः किं वदन्ति? तं पण्डितम् आहुः. पण्डितः, ओ अयं पण्डितः इति सर्वे जनाः वदन्ति इति. यस्य सर्वे समारम्भः कामसङ्कल्पवर्जितः. यद्यपि कर्माणि करोति, अत्र सः तूष्णीं तिष्ठति इति न. ज्ञानी कर्माणि करोति एव. तं दृष्ट्वा अन्ये बुधाः किं वदन्ति? तं दृष्ट्वा अन्ये बुधाः अपि अयं ज्ञानाग्निदग्धकर्म इत्येव वदन्ति सर्वे समारम्भाः. अयं पण्डितः इति. पण्डितं तमाहुः, पण्डितं बुधाः. पण्डितशब्दस्य अर्थः, पण्डितशब्दः अपि अस्माभिः पूर्वमेव दृष्टः. पण्डा आत्मविषयकं ज्ञानम् अस्ति यस्य, सः पण्डितः इति. द्वितीयाध्याये पण्डित इति शब्दः अपि अस्माभिः प्राप्तः. पण्डितशब्दस्य अर्थः पण्डा.
पंडा इति ओरिस्सा देशे अपि प्रान्ते वर्तते वर्तन्ते खलु जनाः पंडा शब्दस्य अर्थः अतीव उत्कृष्टः अर्थः पंडा इत्युक्ते आत्मज्ञानं पंड्य पंडायस्य अस्ति इति सः पंडितः तमाहु पंडितं बुधाः इति स एव पंडितः कस्मात् कारणात् पंडितः यद्यपि सः कर्माणि करोति तस्मिन् किम् अहंभावः न अहंभाव इत्युक्ते अभिमानः नास्ति इति कारणात् सः ज्ञानाग्निदग्धकर्म इति अत्र विषयः इदानीं समयः अतीतः अत्र प्रश्नास्सन्ति वा धन्यवादः आचार्य प्रश्नाः न वर्तते अद्यतिकी तर्हि स्थापयामः हरिः ओम् तत्सत्